श्रीकालरात्रिस्तोत्रम्। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणोद्भागः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां घोरदशकरालाश्यां पीनोन्नतपयोधरां सुखप्रपन्नवदना स्मेरान् सरोरुहां सुखप्रपन्नवदना स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कमबीजस्वरूपिणी कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणोद्भागः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां घोरदशकरालाश्यां पीनोन्नतपयोधरां सुखप्रपन्नवदना स्मेरान् सरोरुहां सुखप्रपन्नवदना स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कमबीजस्वरूपिणी कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी। तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा। कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां। दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम्। अभयं वरदं चैव दक्षिणोद्ध्वागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां। घोरदशकरालाश्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान् सरोरुहां। सुखप्रपन्नवदना स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पध्नी कमदीशकुपान्विता। कामबीजजपान्दा कमबीजस्वरूपिणी। कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा। कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां। दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम्। अभयं वरदं चैव दक्षिणोद्ध्वागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां। घोरदशकरालाश्यां पीनोन्नतपयोधरां। सुखप्रपन्नवदना स्मेरान् सरोरुहां। सुखप्रपन्नवदना स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पध्नी कमदीशकुपान्विता। कामबीजजपान्दा कमबीजस्वरूपिणी। कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणोद्भागः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां घोरदशकरालाश्यां पीनोन्नतपयोधरां सुखप्रपन्नवदनां स्मेरान् सरोरुहां सुखप्रपन्नवदनां स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कमबीजस्वरूपिणी कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणोद्भागः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां घोरदशकरालाश्यां पीनोन्नतपयोधरां सुखप्रपन्नवदनां स्मेरान् सरोरुहां सुखप्रपन्नवदनां स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कमबीजस्वरूपिणी कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। एकवेणी जपाकर्ण पूरा नगना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दना घोरा मुक्तकेशी चतुर्भुजा। कालरात्रिं करालिङ्कां दिव्यां विद्युतमाला विभूषितां दिव्यं लोहवज्रखड्ग वामोधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणोद्भागः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढां घोरदशकरालाश्यां पीनोन्नतपयोधरां सुखप्रपन्नवदना स्मेरान् सरोरुहां सुखप्रपन्नवदना स्मरेरान् सरोरुहाम्। एवं सचिन्तयेत् काल रात्रिं सर्वकामसमृद्ध्यदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कमबीजस्वरूपिणी कुमघ्नी कुलीनर्ति नासिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्ठकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा।